स्क्रीन् दृश्यते वा? आं महोदय। आं महोदय। मङ्गलं करोमि। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि, नमो गुरवे। न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ, मम पाहि गुरो। ह्यः वयं सामान्यसङ्ख्यानां कथनविषये दृष्टवन्तः। अद्य दीर्घसङ्ख्याकथनमिति कथमुच्यते इति वयं पश्यामः। एतस्य अवलोकनं वयं पूर्वमपि किञ्चित् कृतवन्तः। एषा मालिका वा किं सारणिः अस्ति। अत्र 1, 10, 100, सहस्रं क्रमेण तथा समुच्यते इति लिखितमस्ति। 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदं, वृन्दः, खर्वः, निखर्वः, शङ्खः, पद्मः, सागरः, अन्त्यं, मध्यं, परार्धम् इत्युक्ते 10 शून्यानि सन्ति। अत्र 17 0 सन्ति, तदा परार्धम् इति उच्यते संस्कृते। एतस्य स्मरणार्थमपि कश्चन श्लोकः वर्तते। एवमस्ति: 1, 10, 100 चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दः खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रमम् इति। इत्युक्ते अस्मिन् श्लोके क्रमेण दशवृद्ध्या यथाक्रमम् इत्युक्ते एकमेकं एका संख्या अस्ति, अनन्तरम् अपरा संख्या अग्रिमा संख्या अस्ति, तत्र 10 वृद्ध्या 10 वर्धनं भवति। इत्युक्ते 1 0 तत्र वर्धते। एवं सर्वे अत्र श्लोके उक्ताः सन्ति। 1, 10, 100 क्रमेण। अधुना कथं वक्तव्यम् अथवा कथं वयं वक्तुं शक्नुमः संख्याम् इति पश्यामः। दीर्घसंख्या कथनम् इति। लक्षम्। हरि ओम्, श्रूयते वा? ध्वनिः आगच्छति? न श्रूयते महोदय। सम्यक् न श्रूयते। अत्र वर्षा अस्ति, अत्र नेट्वर्क् समस्या अस्ति। अधुना श्रूयते वा सम्यक्? आम्, श्रूयते। आम्। अस्तु। इदानीं पर्यन्तं यदुक्तं तत् श्रुतं वा? आम्, श्रुतम्। अस्तु। सहस्रम्, अयुतं, लक्षम् इति। इत्युक्ते 4,32,678 इति यदि आङ्ग्लभाषया वयं वदामः चेत् एवमस्ति। अधुना एतस्य वयं संस्कृतेन कथम् एतद् वदामः? एतां संख्यां कथं वदामः चेत् लक्षपर्यन्तम् अस्ति चेत् अत्र इति लक्षमस्ति। कथं चेत् वयं ह्यः दृष्टवन्तः संख्यानां वामतो गतिः तथा संख्यानां दक्षिणतः गतिः इति। दक्षिणतो गतिः चेत् वामतः इति पश्यामः चेत् दीर्घं भवति किञ्चित्। कथमिति? 8,37,32,सहस्राधिक 4,00,000 इति। लक्षाणि न भवेत्।
अत्र लक्ष्यमिति भवति। आम्। 8,87,632,430 इति। एवं यदि दक्षिणतः गतिः इत्युक्ते इतः अत्र एतेन क्रमेण 32,000 एतद् अभवत् 678 इति सरलमस्ति। तथा सामान्य भाषणसमये वदनसमये एतस्य उपयोगं वयं कर्तुं सहजतया कर्तुं शक्नुमः। 4,32,678 तत्र सन्धिः भवेत्। सन्धिः करणीयः एव, सन्धिं न कुर्मः इति न। अन्ये अपि कश्चन क्रमाः सन्ति। वस्तुतः गणितशास्त्रेषु अथवा अन्येषु शास्त्रेषु बहवः प्रकाराः उक्ताः सन्ति संख्यां वक्तुम्। एतदस्ति 74,70,000 इत्युक्ते अत्र कियदस्ति? 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं। नियुतम् इत्युक्ते लक्षम् इत्यस्य 10 क्रमः भवति। इत्युक्ते अत्र अस्ति 74,70,000 इति अस्ति चेत् कथमेतदुच्यते? 74,70,000 इति। यदि इतोपि वयं कथं वक्तुं शक्नुमः? अत्र नियुतपर्यन्तम् आगच्छति, नियुतम् इति आगच्छति चेत् 7 नियुतं 47 लक्षानि इति। एवमपि वयं वक्तुं शक्नुमः। अनन्तरम् अन्यः क्रमः 7 नियुत 4,70,000 इति अत्र लिखितमस्ति। 7 नियुत 4,70,000। अनन्तरं यदि इतोपि दीर्घा संख्या अस्ति, अत्र 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदम्। अर्बुदपर्यन्तम् अस्ति अत्र। ध्वनिः आगच्छति किल? आम्, आगच्छति महोदय। अस्तु अस्तु अस्तु। अर्बुदपर्यन्तम् अस्ति। 1, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदम् इति। अर्बुदमस्ति चेत् कथं वदामः वयं? 55 अत्र लिखितमस्ति। 55 कोटिः, 50 कोटि। अनन्तरं 48 लक्ष, 48 लक्ष। अनन्तरं 60,002 एवं। यदि वामतः गति एवं वदामः चेत् 2,60,000 2,60,000 48,55 कोटयः इति वक्तव्यम्। इत्युक्ते द्विधा वयं वक्तुं शक्नुमः। परन्तु दक्षिणतः गतिः इति तिरुपति ध्वनि सम्यक् श्रूयते जी। न श्रूयते महोदय। अनन्तरं ध्वनि सम्यक् न श्रूयते।
हरि ओम् ध्वनिः न आगच्छति। श्रूयते वा अधुना? इदानीं श्रूयते जि। क्षम्यताम्, अत्र वृष्टिकारणेन समस्या भवति। पुनः एकवारं स्क्रीन् शेर् करोमि। दृश्यते? आम् दृश्यते। सरलतया तां संख्यां वयं वक्तुं शक्नुमः, परन्तु तत्र क्रमं पश्यन्तु। गणनां कुर्वन्तु। 1, 10, 100, 1000। हिन्दीभाषायाम् अथवा अस्माकं या स्थानीयभाषा अस्ति तस्यां भाषायामपि वयं कुर्मः। हिन्दीभाषायाम् एवं इकाई, ढाई, सैकड़ा, हजार, 10,000, लाख, 10 लाख एवम् उच्यते। संस्कृते 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदम् एवं वक्तुं शक्नुमः। इतोपि दीर्घा संख्या अस्ति। अत्र पश्यन्तु कियती दीर्घा अस्ति। कथमस्ति? 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदम्। अत्र वयम् अर्बुदपर्यन्तं दृष्टवन्तः। अधुना अग्रे अपि अस्ति अत्र तु। 1, 10, 100, सहस्रम्, अयुतं, लक्षं, नियुतं, कोटिः, अर्बुदम्, वृन्दः, खर्वः, निखर्वः, पद्मः, आगरः तथा अन्त्यम्। अन्त्यमस्ति, मध्यमस्ति? आम्, अन्त्यमस्ति। एवं बहु दीर्घा संख्या अस्ति। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15। 15 संख्याः सन्ति। कथं वदामि चेत् 12 पद्म। अधुना 12 पद्म इति उच्यते। पश्यन्तु, तत्र पद्म इति अस्ति। वस्तुतः तत्र सागरपर्यन्तम् अस्ति, परन्तु 12 इति मेलयित्वा वदामः चेत् तथा आगच्छति। 12 पद्म, 47 निखर्वः, 47 निखर्वः, अनन्तरं पुनः 47 वृन्दः, पुनः 20 कोटिः, 56 लक्ष, 70 सहस्राणि। पश्यन्तु, एकनिमिषम्, भवतां कृते अन्यथा एकं दर्शयामि। आम्, अधुना अत्र पश्यन्तु। अत्र वयम् अधुना द्रष्टुं शक्नुमः। पश्यन्तु, 12 पद्म। 12 पद्म इत्युक्ते अत्र पद्म अस्ति। 12 पद्म इत्युक्ते एकसागर तथा अन्ते अग्रे पद्म इति मिलित्वा वयं वदामः चेत् 12 पद्म इति भवति। यथा अहं लक्षमिति अपि वक्तुं शक्नुमः। यदि
द्वादश नियुत लक्ष्यं वदामि इत्युक्ते एकनियुतम् अस्ति तत्, यतोहि दशवृद्ध्या यथा क्रमम्, यतोहि एकसङ्ख्यातः अग्रिमा सङ्ख्या आगच्छति तत्र 10 वर्धनं भवति, इत्युक्ते एकस्य शून्यस्य वर्धनं भवति। अतः अत्र 12 पद्म, अनन्तरमस्ति 47 निखर्व, 47 निखर्व। पद्म अनन्तरं शङ्खः कुत्र गतः इति प्रश्नः आगच्छति। पद्मानन्तरं साक्षात् निखर्वः किमर्थं चेत् वयम् अहम् उक्तवान् दशवृद्ध्या यथा क्रमम् इति अस्ति, इत्युक्ते यदि एकां सङ्ख्यां त्यजामः चेत् द्वयम् आगच्छति, इत्युक्ते 12 यदि अहं पद्म वदामि चेत् तत्र एकसागरः अस्ति, यतोहि एकं शून्यम् अथवा एका सङ्ख्या वर्धते तत्र अग्रिमः क्रमः यः अस्ति 12 पद्म इत्युक्ते एकसागर भवति। अत्र 47 निखर्व अस्ति चेत् 0.7 इति शङ्खः भवति। 47 निखर्वः अनन्तरं पुनः 47, अधुना खर्व इति न आगच्छति, अधुना आगच्छति वृन्दः, 47 वृन्दः, पुनः 20 कोटिः, अर्बुदं न आगच्छति, 20 कोटिः, पुनः 50 लक्ष, अनन्तरं 70 लक्षान्तरं साक्षात् सहस्राणि आगच्छति। अत्र एकस्य मध्ये मध्ये एकस्याः सङ्ख्यायाः त्यजनं भवति, यतोहि वयं मेलयित्वा वदामः, एकामेकां सङ्ख्यां न वदामः, सङ्ख्याद्वयं वदामः। अतः यत् सम्यक् न श्रूयते महोदय, ध्वनि ध्वनि सम्यक् न श्रूयते। न श्रूयते वा अधुनापि? श्रूयते, सम्यक् न श्रूयते। खण्डितः भवति वा? आम्, अधुना आगच्छति, वदतु महोदय। अधुना श्रूयते वा? श्रूयते महोदय। अस्तु अस्तु, इत्युक्ते अहं वदन् आसं यत् अत्र दशवृद्ध्या यथाक्रमम् इति अस्ति, अर्थात् एकां सङ्ख्यां त्यजामः, यदि द्वयं मेलयित्वा वदामः चेत् एका सङ्ख्या मध्ये त्यक्ता भवति। यथा 10 100 इति यदि अहं वदामि आङ्ग्लभाषायां चेत् स्वयमेव 1000 इति भवति। तथैव अत्रापि 12 पद्म इति वदामः चेत् 1.2 इति सागरः भवति। यदि 12 पद्म वदामि चेत् 1.2 इति सागरः भवति। एवमेव अत्र 12 पद्म चेत् 1.2 सागर इति भवेत्। 12 पद्म 47 निखर्व, 47 निखर्वः, अधुना पद्मः शङ्खः इति त्यक्तः, निखर्वः इति आगच्छति। पुनः वृन्दः, 47 वृन्दः आगच्छति, खर्व एतस्य त्यागः, यतोहि वयं सङ्ख्याद्वयं मेलयित्वा वदामः। पुनः 20 कोटिः, पुनः 46 लक्ष, पुनः 70 सहस्राणि। एवं बृहतीं सङ्ख्यां, दीर्घां सङ्ख्यां वयं वक्तुं शक्नुमः। वारं वारम् अभ्यासेन एतत् शक्यते। वयं प्रारम्भे लघु लघु सङ्ख्यानां विषये वदामः, अनन्तरं शनैः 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 वयं यदा अभ्यासं कुर्मः तदा भवति, परन्तु तस्मात् पूर्वम् एतस्य श्लोकस्य स्मरणम् आवश्यकमस्ति। 1 10 100 चैव सहस्रमयुतं तथा लक्षं च नियुतं चैव कोटिरर्बुदमेव च वृन्दः खर्वो निखर्वश्च शङ्खः पद्मश्च सागरः
अन्त्यं मध्यं परार्धं च दशवृत्ति यथाक्रमम् इति। तथा च अत्र वस्तुतः अत्र पश्यन्तु, अत्र 17 संख्याः सन्ति। चेत् यदि इतोपि बृहती कापि संख्या अस्ति, 20 तस्मिन् तस्यां 20 संख्याः आगच्छन्ति, अथवा 30 अथवा इतोपि अधिका, चेत् तस्याः कृते तां वक्तुं कश्चन विशेषः प्रकारः भवति। इदानीम् अहमपि तं न जानामि प्रकारं, कदाचित् वयं एषा संख्या अस्ति, कः वदति, का वक्तुम् इच्छति? चतुर्लक्ष 33 सप्तषष्टिः न न न, हो गया अभवत् न एतत् त्यक्तं भवतः। हाँ हाँ चतुर्लक्ष 33,000 पंचशता सप्तषष्टिः। सम्यक् महोदय, उत्तमम्। धन्यवाद। 4,63,576 सम्यक् महोदय। आम्, कः वक्तुमिच्छति? प्रयासं कुर्वन्तु एतस्य कृते, एतस्याः कृते। आम्, हरि ओम्। नमस्ते, अहं वदामि प्रयासम्। आम्, एकं शतं, एकं दश शतं, सहस्रं, दशसहस्रं, लक्षं, नियुक्तं, कोटिः, अर्बुदम्। एक अर्बुदं 25 कोटिः। न यदि एक अर्बुदं वदति चेत् भवत्या अत्र 25 वदति चेत् न्यूतम् इति आगच्छति। मेलयित्वा वदति खलु। एक अर्बुदं द्विकोटिः। शुद्धं वा? द्विकोटिः वा जि? शुद्धं, परन्तु कथम् एवं कथं कथयति? अग्रे 12 कोटि। 12 अर्बुद। 12 कोटिः इति अपि वक्तुं न, एक अर्बुदं सत्यम्। एक अर्बुदं 25 न्यूतं तर्हि 60 लक्षं 8 सहस्रं 300। सम्यक् अस्ति महोदय। सम्यक्। पुनः वदामि वा? वदतु। वस्तुतः सम्यक् अस्ति। पुनः वदतु। तं वयं शक्नुमः।
द्वयमपि आं वदामि वदामि। एक अर्बुदम् अथवा 12 कोटि किमपि वक्तुं शक्नुमः। एक अर्बुदम् अनन्तरं यदि संख्या द्वयं स्वीकरोति चेत् पश्यतु अत्र अर्बुदतः एका संख्या न्यूना इति कोटि अस्ति, परन्तु यदि भवती संख्या द्वयं चिनोति चेत् कोटिति त्यक्त्वा नियुत प्रति गच्छति। अवगतं वा? एतत् अवगतं वा? यदि एतत् अवगम्यते चेत् वक्तुं शक्नोति। अवगतं महोदय। एक अर्बुदं 25 नियुतं 76 अयुतम् अनन्तरं 8300 अथवा 12 कोटिः 56 लक्ष 78,300 एवं किमपि वयं वक्तुं शक्नुमः। अवगतम्? अवगतं महोदय। सम्यक् सम्यक्। अग्रे कः का प्रयासं करोति? षट्लक्षं अष्टपञ्चाशत् सहस्रं अष्टसप्तति अष्ट तु अत्र आगतम्। 6,58,000। अधुना संख्या त्रयम् अवशिष्टम्। त्रयं महोदय। सप्त अस्ति महोदय। षट्सप्ततिः कदा महोदय? 760 परन्तु कथं वदिष्यति? 760 अस्ति, परन्तु यदि भवती 76 इति वदति चेत् अन्ते शून्यं कथं वदति? शतं वक्तव्यं वा? 700 700+700। आम्, एवमपि वक्तुं शक्नोति। सम्यक् सम्यक् महोदय। अन्तिम अग्रे कः का प्रयासं करोति? महोदय, 760 अपि उचितम्। उपरि 760। 760। महोदय, वाणी न आगच्छति। न श्रूयते। 6,58,760 एवं श्रूयते वा? आं श्रूयते। आम्, अधुना श्रूयते। अस्तु। लक्ष्मी महोदया उक्तवती सः क्रमः अपि उचितः, एषः अपि उचितः। आम्, अन्तिमा संख्या कः का इच्छति? चतुर्कोटि आम् 350 6,750। पुनः वदतु पुनः।
चतुर्कोटि त्रिपञ्चाशत् लक्षं सप्तसहस्र षट् पञ्चाशत्। सम्यक् महोदय, सम्यक्। एवमेव अत्र एवमेव उच्यते। एवं वयं दीर्घं संख्यां वक्तुं महोदय शक्नुमः। वयम् इतोपि अहमपि इसको बोलना चाहते हैं। आम चतुः न्यूतं पंचलक्षम। हाँ, न्यूत में 6 जीरो होते हैं, 6 शून्याः सन्ति। 2 2 4 2 6। अस्तु वदतु। चतुः न्यूतं पंचलक्षम सप्तत्रिंशत् सहस्रम 650। पुनः एकवारं वदतु। हाँ महोदय, चतुः न्यूतं पंचलक्षम 637,000 650। न 50 इति एव। 50 इति। हाँ, सम्यक् अस्ति वा? सम्यक्। सुषमा महोदय, क्षम्यताम्, अहमपि तत्र ध्यानं न दत्तवान्। महोदय सम्यक् कृत्वा कोटिः न ध्वनिः न आगच्छति। न ध्वनिः न आगच्छति। अधुना श्रूयते? अधुना श्रूयते। अस्तु अस्तु अस्तु, सम्यक्। एवं वयं सम्यक् रूपेण प्रयासम् अभ्यासं कुर्मः चेत् इतोपि अद्य ध्वनिः अपि वारं वारं खण्डितः भवति। इतोपि कश्चन लघु विषयः अस्ति, परन्तु अस्तु, वयं कुर्मः एकवारं। दूरवाणीसङ्ख्या कथनम् इति अत्र हलन्त भवेत्। दूरवाणीसङ्ख्या कथनम् इत्युक्ते अस्माकं दूरवाणीसङ्ख्या अस्ति कस्यापि चेत् कथं वक्तुं शक्नुमः संस्कृतेन। संख्या भवति या सर्वदा दक्षिणतः एव उच्यते। दक्षिणतः इत्युक्ते एतः एवम्, एतेन क्रमेण वक्तव्यम्। चेत् वयं सर्वे एवमेव वदामः। द्विधा उच्यते इत्युक्ते द्विप्रकारेण वक्तुं शक्नुमः। संख्या द्वयम् उक्त्वा, यथा अत्र संख्यां द्वयं कृत्वा वयं वक्तुं शक्नुमः। द्वितीयः प्रकारः पृथक् पृथक् एकैकम् अङ्कं संख्या महोदय ध्वनिः पुनः न आगच्छति। ध्वनि श्रूयते। न श्रूयते? अधुना यदा श्रूयते। भवान् श्रूयते पृच्छति तदा आगच्छति। अस्तु, अधुना सम्यक् अस्ति किम्? आम्, सम्यक् अस्ति। अस्तु, इत्युक्ते संख्यां द्वयं स्वीकृत्य वयं वक्तुं शक्नुमः। वयं सामान्यरूपेण स्थानीयभाषायाम् अथवा अस्माकं भाषायाम् एवमेव वदामः। यथा 86, 45, 32, 65, 67 एवं वदामः। 86, 45, 32, 65, 67 एवम्। एकामेकं संख्यामपि वक्तुं शक्नुमः। 8 एषा संख्या अस्ति। 8 6 4 5 3 2 6 5 7 6 एवमपि वयं वक्तुं शक्नुमः।
द्वितीयः क्रमः इत्युक्ते पृथक् पृथक् वदनम् इति सरलः भवति। अधुना अत्र संख्यात्रयः लिखिताः, अहमेवमेव लिखितवान्, भवन्तः न चिन्तयन्तु कस्यापि संख्या अस्ति। कः का वक्तुम् इच्छति, प्रयासं करोतु। आम्। प्रकारद्वयेन एव कुर्मः। अस्तु महोदय। 9 5 1 4 2 2 षड् 2 षड् 8। अन्यक्रमेण अपि वदतु। आम् महोदय। 95 14 14 22 62 68। सम्यक्। धन्यवाद। संख्या अस्ति। पुनः ध्वनिः गतः वा? न, अधुना श्रूयते। अष्ट अस्तु, वदतु। 8 7 5 7 9 7 षट् 1 4 त्रीणि। सम्यक् महोदय। अन्यक्रमेण अपि सप्त सप्त षट् सप्ताषट् अष्टपञ्चाशत्। महोदय श्रूयते वा? श्रूयते। 97 अस्ति। महोदय। 87 महोदय। आम् 87। आम् 87 57 सम्यक् वा महोदय? आम् सम्यक्। न श्रूयते वा? न श्रूयते महोदय। सम्यक् अस्ति महोदय, अग्रे वदतु। 97 61 आम् 61 आम् 3 4 3 आम् सम्यक् वा महोदय? अथवा 43। आम् 43 अथवा 43। 43 श्रूयते वा? अधुना श्रूयते महोदय। यदा आवश्यकता अस्ति तर्हि न श्रूयते, पश्चात् श्रूयते। सम्यक् वा? सुषमा भगिनी श्रूयते वा? भवत्याः ध्वनि श्रूयते, हरि ओम्। महोदयस्य आगच्छति वा? ध्वनिः न श्रूयते। आं भगिनी, अस्तु। मम ध्वनिः हरि ओम्। इदानीं
इदानीं श्रूयते महोदय। हा अस्तु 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 चेत् एषा अन्तिमा संख्या अस्ति सर्वे स्वयमेव अभ्यासं कुर्वन्तु नेट्वर्क् समस्या अस्ति वयम् अधुना अस्तु। समापयामः अस्तु महोदय। श्वः एतस्य एकवारं पुनः एतत् श्वः पुनः पश्यामः तदा प्रश्नानपि श्वः पृच्छन्तु कृपया अस्तु महोदय। नेट्वर्क् अस्तु समस्या अस्तु अस्ति महोदय। आम् शान्तिमन्त्रम् उक्त्वा विरमामि अस्तु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 अस्तु नमस्काराः वयं श्वः मिलिताः स्मः नमो नमः महोदय, धन्यवादः। धन्यवादः। नमः प्रणामाः प्रणामाः